ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। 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 ॐ ह्रीं
श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं
सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः। ॐ ह्रीं श्रीं क्लीं सौः जगत्प्रसूतियै नमः।